Devdham wish you and your family happy life. Organized by Devdham. भ्यो नमः। हरिः ओम। अत समर्पणे विनियोगः। प्रधान संकल्पोचित प्रकारेण अस्य यजमानस्य गोत्रोत्पन्नस्य वत्सगोत्रोत्पन्नस्य प्राची मिश्रा नाम्नीः गुलाबजल समर्पयामि। गौतम गोत्रोत्पन्नस्य प्रीता सिंह नाम्नीः गुलाबजलं समर्पयामि। अन्यगोत्रोत्पन्नस्य काश्यपगोत्रोत्पन्नस्य तुषा शर्मा नामधेयस्य गुलाबजलं समर्पयामि। अन्यगोत्रोत्पन्नस्य आत्रेयसगोत्रोत्पन्नस्य तेजस हर्षा मेलकोटे नामधेयस्य गुलाबजलं समर्पयामि। अन्यगोत्रोत्पन्नस्य काश्यपगोत्रोत्पन्नस्य अपर्णा बजाज नाम्नीः गुलाबजलं समर्पयामि। अन्यगोत्रोत्पन्नस्य भूरीयवरगोत्रोत्पन्नस्य किशन महेश स्वामी नामधेयस्य गुलाबजलं समर्पयामि। अन्यगोत्रोत्पन्नस्य काश्यपगोत्रोत्पन्नस्य वी संतोष कुमार नामधेयस्य गुलाबजलं समर्पयामि। अन्यगोत्रोत्पन्नस्य नयन गोत्रोत्पन्नस्य गौरव चौधरी नामधेयस्य गुलाबजलं समर्पयामि। अन्यगोत्रोत्पन्नस्य काश्यपगोत्रोत्पन्नस्य हेमन्तधरा नामधेयस्य गुलाबजलं समर्पयामि। अन्यगोत्रोत्पन्नस्य काश्यपगोत्रोत्पन्नस्य मदनलाल अरोरा नामधेयस्य गुलाबजलं समर्पयामि। अन्यगोत्रोत्पन्नस्य वाशिष्ठगोत्रोत्पन्नस्य माताजी नामधेयस्य गुलाबजलं समर्पयामि। यजमानस्य स्वारस्य अन्यगोत्रोत्पन्नस्य वत्सगोत्रोत्पन्नस्य प्राची मिश्रा नाम्नीः नागनागिनी समर्पयामि। अन्यगोत्रोत्पन्नस्य गौतमगोत्रोत्पन्नस्य प्रीता सिंह नाम्नीः नागनागिनीं समर्पयामि। अन्यगोत्रोत्पन्नस्य काश्यपगोत्रोत्पन्नस्य जलजाबाई नाम्नीः नागनागिनीं समर्पयामि। अन्यगोत्रोत्पन्नस्य वाशिष्ठगोत्रोत्पन्नस्य सचिन सोमकुमार नामधेयस्य नागनागिनीं समर्पयामि। काश्यपगोत्रोत्पन्नस्य तुषार शर्मा नामधेयस्य नागनागिनीं समर्पयामि। पश्पनेति गोत्रोत्पन्नस्य बी नागराजु नामधेयस्य नागनागिनीं समर्पयामि। आत्रेयस गोत्रोत्पन्नस्य तेजेश हर्षा मेलकोटे नामधेयस्य नागनागिनीं समर्पयामि। काश्यपगोत्रोत्पन्नस्य अपर्णा बजाज नामधेयस्य नागनागिनीं समर्पयामि। भूरियवरगोत्रोत्पन्नस्य किशन महेश स्वामी नामधेयस्य नागनागिनीं समर्पयामि। कौण्डिन्यगोत्रोत्पन्नस्य शुभा भण्डारकर नामधेयस्य नागनागिनीं समर्पयामि। अन्यगोत्रोत्पन्नस्य काश्यपगोत्रोत्पन्नस्य वी संतोष कुमार नामधेयस्य नागनागिनीं समर्पयामि। अन्यगोत्रोत्पन्नस्य नयनगोत्रोत्पन्नस्य गौरव चौधरी नामधेयस्य नागनागिनीं समर्पयामि। भारद्वाज गोत्रोत्पन्नस्य मधुर शर्मा नामधेयस्य नागनागिनीं समर्पयामि। काश्यपगोत्रोत्पन्नस्य हेमन्तधरा नामधेयस्य नागनागिनीं समर्पयामि। काश्यपगोत्रोत्पन्नस्य मदनलाल अरोरा नामधेयस्य नागनागिनीं समर्पयामि। काश्यपगोत्रोत्पन्नस्य रतन मुरलीधरन नामधेयस्य नागनागिनीं समर्पयामि। वत्सगोत्रोत्पन्नस्य हरीश्चंद्र मिश्रा नामधेयस्य नागनागिनीं समर्पयामि। वाशिष्ठगोत्रोत्पन्नस्य माताजी नामधेयस्य नागनागिनीं समर्पयामि। यजमानस्य सहकुटुम्बानां सपरिवारस्य नागनागिनीं देवता समर्पयामि। अन्यगोत्रोत्पन्नस्य वत्सगोत्रोत्पन्नस्य प्राची मिश्रा नाम्नीः पुष्पमालिकां समर्पयामि। गौतमगोत्रोत्पन्नस्य प्रीता सिंह नाम्नीः पुष्पार्चनं समर्पयामि। काश्यपगोत्रोत्पन्नस्य। तुषार शर्मा नामधेयस्य पुष्पार्चनं समर्पयामि। पेण्टिगरगोत्रोत्पन्नस्य लोकेश्वरी नाम्नीः पुष्पार्चनं समर्पयामि। आत्रेय सगोत्रोत्पन्नस्य तेजेश हर्षा मेलकोटे नामधेयस्य पुष्पार्चनं समर्पयामि। काश्यपगोत्रोत्पन्नस्य अपर्णा बजाज नाम्नीः पुष्पार्चन पूजां समर्पयामि। कौण्डिन्यगोत्रोत्पन्नस्य शुभा भण्डारकर नामधेयस्य पुष्पार्चन पूजां समर्पयामि। काश्यपगोत्रोत्पन्नस्य वी संतोष कुमार नामधेयस्य पुष्पार्चन पूजां समर्पयामि। नयनगोत्रोत्पन्नस्य गौरव चौधरी नामधेयस्य पुष्पार्चन पूजां समर्पयामि। काश्यपगोत्रोत्पन्नस्य हेमन्तधरा नामधेयस्य पुष्पार्चन पूजां समर्पयामि। गर्गगोत्रोत्पन्नस्य योगेश शर्मा नामधेयस्य पुष्पार्चन पूजां समर्पयामि। काश्यपगोत्रोत्पन्नस्य मदनलाल अरोरा नामधेयस्य पुष्पार्चन पूजां समर्पयामि। वत्सगोत्रोत्पन्नस्य हरीश्चंद्र मिश्रा नामधेयस्य पुष्पार्चन पूजां समर्पयामि। वाशिष्ठगोत्रोत्पन्नस्य माताजी नाम्नीः पुष्पार्चन पूजां समर्पयामि। अन्यगोत्रोत्पन्नस्य वत्सगोत्रोत्पन्नस्य प्राची मिश्रा नाम्नीः गंगाजलं समर्पयामि। गौतमगोत्रोत्पन्नस्य प्रीता सिंह नाम्नीः गंगाजलं समर्पयामि। कृत्सचयगोत्रोत्पन्नस्य पार्थसारथी पंडा नामधेयस्य गंगाजलं समर्पयामि। वाशिष्ठगोत्रोत्पन्नस्य सचिन सोमकुमार नामधेयस्य गंगाजलं समर्पयामि। आत्रेयसगोत्रोत्पन्नस्य तेजेश हर्षा मेलकोटे नामधेयस्य गंगाजलं समर्पयामि। शाण्डिल्यगोत्रोत्पन्नस्य रितेश ओझा नामधेयस्य गंगाजलं समर्पयामि। काश्यपगोत्रोत्पन्नस्य अपर्णा बजाज नाम्नीः गंगाजलं समर्पयामि। भूरियवरगोत्रोत्पन्नस्य कृष्णमहेश स्वामी नामधेयस्य गंगाजलं समर्पयामि। कौण्डिन्यगोत्रोत्पन्नस्य शुभ भण्डारकर नामधेयस्य गंगाजलं समर्पयामि। काश्यपगोत्रोत्पन्नस्य वी संतोष कुमार नामधेयस्य गंगाजलं समर्पयामि। नयनगोत्रोत्पन्नस्य गौरव चौधरी नामधेयस्य गंगाजलं समर्पयामि। काश्यपगोत्रोत्पन्नस्य हेमन्तधरा नामधेयस्य गंगाजलं समर्पयामि। गर्गगोत्रोत्पन्नस्य योगेश शर्मा नामधेयस्य गंगाजलं समर्पयामि। काश्यपगोत्रोत्पन्नस्य मदनलाल अरोरा नामधेयस्य गंगाजलं समर्पयामि। वाशिष्ठगोत्रोत्पन्नस्य माताजी नाम्नीः गंगाजलं समर्पयामि। साल्य ऋषिगोत्रोत्पन्नस्य प्रतिभा सुरेश नामधेयस्य गंगाजलं समर्पयामि। सकुटुम्बानां सपरिवारस्य गंगाजलं समर्पयामि। गोत्रोत्पन्नस्य वत्सगोत्रस्य प्राची मिश्रा नाम्नीः रुद्राक्षं समर्पयामि। गौतमगोत्रोत्पन्नस्य प्रीता सिंह नाम्नीः रुद्राक्षं समर्पयामि। वाशिष्ठगोत्रोत्पन्नस्य सचिन सोमकुमार नामधेयस्य रुद्राक्षं समर्पयामि। काश्यपगोत्रोत्पन्नस्य तुषार शर्मा नामधेयस्य रुद्राक्षं समर्पयामि। आत्रेयसगोत्रोत्पन्नस्य तेजेश हर्षा मेलकोटे नामधेयस्य रुद्राक्षं समर्पयामि। कौण्डिन्यगोत्रोत्पन्नस्य शुभा भण्डारकर नामधेयस्य रुद्राक्षं समर्पयामि। काश्यपगोत्रोत्पन्नस्य सुनील विश्वास नामधेयस्य रुद्राक्षं समर्पयामि। काश्यपगोत्रोत्पन्नस्य वी संतोष कुमार नामधेयस्य रुद्राक्षं समर्पयामि। काश्यपगोत्रस्य हेमन्तधरा नामधेयस्य रुद्राक्षं समर्पयामि। शाण्डिल्यगोत्रोत्पन्नस्य प्रीतम शर्मा नामधेयस्य रुद्राक्षं समर्पयामि। भारद्वाजगोत्रोत्पन्नस्य कनिका भण्डारी नाम्नी रुद्राक्षं समर्पयामि। काश्यपगोत्रोत्पन्नस्य मदनलाल अरोरा नामधेयस्य रुद्राक्षं समर्पयामि। वत्सगोत्रोत्पन्नस्य हर्षचन्द्रमिश्रा नामधेयस्य हरीश्चन्द्रमिश्रा नामधेयस्य रुद्राक्षं समर्पयामि। वासिष्ठगोत्रोत्पन्नस्य माताजी नाम्नीः रुद्राक्षं समर्पयामि। अश्विन बी नामधेयस्य रुद्राक्षं समर्पयामि। साल्यश्री गोत्रोत्पन्नस्य सुरेश नामधेयस्य रुद्राक्षं समर्पयामि। सकुटुम्बानां सपरिवारस्य रुद्राभिषेकपूजां समर्पयामि। अन्यगोत्रोत्पन्नस्य वत्सगोत्रोत्पन्नस्य प्राची मिश्रा नाम्नीः बिल्वपत्रं समर्पयामि। गौतमगोत्रोत्पन्नस्य प्रीता सिंह नाम्नीः बिल्वपत्रं समर्पयामि। कुत्सचयगोत्रोत्पन्नस्य पार्थसारथी पंडा नामधेयस्य बिल्वपत्रं समर्पयामि। वाशिष्ठगोत्रोत्पन्नस्य सचिन सोमकुमार नामधेयस्य बिल्वपत्रं समर्पयामि। काश्यपगोत्रोत्पन्नस्य तुषार शर्मा नामधेयस्य बिल्वपत्रं समर्पयामि। पस्पनेटि गोत्रोत्पन्नस्य नागराजु नामधेयस्य बिल्वपत्रं समर्पयामि। आत्रेय सगोत्रोत्पन्नस्य तेजस हर्षा मेलकोटे नामधेयस्य बिल्वपत्रं समर्पयामि। भारद्वाज गोत्रोत्पन्नस्य हरितर किशन दे नामधेयस्य बिल्वपत्रं समर्पयामि। शाण्डिल्य गोत्रोत्पन्नस्य रितेश ओझा नामधेयस्य बिल्वपत्रं समर्पयामि। शाण्डिल्य गोत्रोत्पन्नस्य शर्मिष्ठा पौल नामधेयस्य बिल्वपत्रं समर्पयामि। काश्यपगोत्रोत्पन्नस्य अपर्णा बजाज नाम्नीः बिल्वपत्रं समर्पयामि। कौशिकगोत्रोत्पन्नस्य सुविधा बालकृष्ण सोहानी नामधेयस्य बिल्वपत्रं समर्पयामि। भूरियवरगोत्रोत्पन्नस्य किशन महेश स्वामी नामधेयस्य बिल्वपत्रं समर्पयामि। कौण्डिन्यगोत्रोत्पन्नस्य शुभा भण्डारकर नामधेयस्य बिल्वपत्रं समर्पयामि। गर्गगोत्रोत्पन्नस्य शिवी सुहाने नामधेयस्य बिल्वपत्रं समर्पयामि। काश्यपगोत्रोत्पन्नस्य वे संतोष कुमार नामधेयस्य बिल्वपत्रं समर्पयामि। नयनगोत्रोत्पन्नस्य गौरव चौधरी नामधेयस्य बिल्वपत्रं समर्पयामि। काश्यपगोत्रोत्पन्नस्य हेमन्तरा नामधेयस्य बिल्वपत्रं समर्पयामि। गर्गगोत्रोत्पन्नस्य योगेश शर्मा नामधेयस्य बिल्वपत्रं समर्पयामि। शाण्डिल्यगोत्रोत्पन्नस्य प्रीतम शर्मा नामधेयस्य बिल्वपत्रं समर्पयामि। पालाक्यगोत्रोत्पन्नस्य सतीश नामधेयस्य बिल्वपत्रं समर्पयामि। पालाक्यगोत्रोत्पन्नस्य सतीश नामधेयस्य बिल्वपत्रं समर्पयामि। कनिया नामधेयस्य बिल्वपत्रं समर्पयामि। आलिगोन गोत्रोत्पन्नस्य चिंटू सेहा सहा नामधेयस्य बिल्वपत्रं समर्पयामि। पराशर गोत्रोत्पन्नस्य देवानंद उपाध्याय नामधेयस्य बिल्वपत्रं समर्पयामि। काश्यप गोत्रोत्पन्नस्य मदनलाल अरोरा नामधेयस्य बिल्वपत्रं समर्पयामि। शिव पराशर गोत्रोत्पन्नस्य देवानंद उपाध्याय नामधेयस्य काश्यप गोत्रोत्पन्नस्य मदनलाल अरोरा नामधेयस्य बिल्वपत्रं समर्पयामि। शिवगोत्रोत्पन्नस्य पृथ्वीराजन् नामधेयस्य बिल्वपत्रं समर्पयामि। पराशर गोत्रोत्पन्नस्य आदित्य पराशरं नामधेयस्य बिल्वपत्रं समर्पयामि। वत्सगोत्रोत्पन्नस्य हरिश्चंद्र मिश्रा नामधेयस्य बिल्वपत्रं समर्पयामि। वाशिष्ठगोत्रोत्पन्नस्य माताजी नाम्नीः बिल्वपत्रं समर्पयामि। आलिगोन् गोत्रोत्पन्नस्य चिंटू शाह नामधेयस्य बिल्वपत्रं समर्पयामि। स कुटुम्बानां सपरिवारस्य बिल्वपत्रार्चन पूजां समर्पयामि। अन्यगोत्रोत्पन्नस्य वत्सगोत्रोत्पन्नस्य प्राची मिश्रा नाम्नीः दत्तूरपुष्पं समर्पयामि। गौतमगोत्रोत्पन्नस्य प्रीता सिंह नाम्नीः दत्तूरपुष्पं समर्पयामि। अन्यगोत्रोत्पन्नस्य कृत्सजयगोत्रोत्पन्नस्य पार्थसारथी पण्डा नामधेयस्य दत्तूरपुष्पं समर्पयामि। वाशिष्ठगोत्रोत्पन्नस्य सचिन सोमकुमार नामधेयस्य दत्तूरं समर्पयामि। काश्यपगोत्रोत्पन्नस्य तुषार शर्मा नामधेयस्य दत्तूरं समर्पयामि। पस्पनेटि गोत्रोत्पन्नस्य बी नागराजु नामधेयस्य दत्तूरं समर्पयामि। आत्रेयस गोत्रोत्पन्नस्य तेजेश हर्षा मेलकोटे नामधेयस्य दत्तूरं समर्पयामि। हरितर कृष्णाडे नामधेयस्य दत्तूरं समर्पयामि। भाष्यस्य गोत्रोत्पन्नस्य ज्योतिप्रसाद पत्रा नामधेयस्य समिता पात्रा नाम्निः दत्तूरं समर्पयामि। अन्यगोत्रोत्पन्नस्य शाण्डिल्यगोत्रस्य रितेश ओझा नामधेयस्य दत्तूरं समर्पयामि। शाण्डिल्यगोत्रस्य रितेश ओझा नामधेयस्य दत्तूरं समर्पयामि। शाण्डिल्यगोत्रोत्पन्नस्य शर्मिष्ठा पौल नामधेयस्य दत्तूरं समर्पयामि। काश्यपगोत्रोत्पन्नस्य अपर्णा बजाज नाम्नेः दत्तूरं समर्पयामि। उत्पन्नस्य सुविधा बालकृष्ण सुहानी नाम्नेः दत्तूरं समर्पयामि। भूरिಯವರ गोत्रोत्पन्नस्य किशन महेश स्वामी नामधेयस्य दत्तूरं समर्पयामि। कौंडिन्य गोत्रोत्पन्नस्य शुभा भंडारकर नाम्नेः दत्तूरं समर्पयामि। गर्ग गोत्रोत्पन्नस्य शिवी सुहाने नाम्नेः दत्तूरं समर्पयामि। काश्यप गोत्रोत्पन्नस्य वी संतोष कुमार नामधेयस्य दत्तूरं समर्पयामि। नैन गोत्रोत्पन्नस्य गौरव चौधरी नामधेयस्य दत्तूरं समर्पयामि। भूरा गोत्रोत्पन्नस्य आर्ती नाम्नेः दत्तूरं समर्पयामि। काश्यप गोत्रोत्पन्नस्य हेमन्तधरा नामधेयस्य दत्तूरं समर्पयामि। शाण्डिल्य गोत्रोत्पन्नस्य प्रीतम शर्मा नामधेयस्य दत्तूरं समर्पयामि। विरञ्चु मन्दर गोत्रोत्पन्नस्य रामनारायण भव्य ऋषित नाम्निः पडियाल गोत्रोत्पन्नस्य दत्तूरं समर्पयामि। काश्यप गोत्रोत्पन्नस्य मदनलाल अरोरा नामधेयस्य दत्तूरं समर्पयामि। काश्यप गोत्रोत्पन्नस्य रतन मुरलीधरन नामधेयस्य दत्तूरं समर्पयामि। वाशिष्ठ गोत्रोत्पन्नस्य माताजी नाम्निः दत्तूरं समर्पयामि। सह कुटुम्बानां सपरिवारस्य दत्तूरं समर्पयामि। गोत्रोत्पन्नस्य वत्स गोत्रोत्पन्नस्य प्राची मिश्रा नाम्निः दहीं समर्पयामि। गौतम गोत्रोत्पन्नस्य प्रीता सिंह नाम्निः दधिं समर्पयामि। कृत्साचय गोत्रोत्पन्नस्य प्रशांति पंडा नाम्निः दहीं समर्पयामि। वाशिष्ठ गोत्रोत्पन्नस्य सचिन सोमकुमार नामधेयस्य दहीं समर्पयामि। काश्यप गोत्रोत्पन्नस्य तुषार शर्मा नामधेयस्य दधिं समर्पयामि। आत्रेयस गोत्रोत्पन्नस्य तेजेश हर्षा मेलकोटे नामधेयस्य दधिं समर्पयामि। काश्यप गोत्रोत्पन्नस्य अपर्णा बजाज नाम्निः दधिं समर्पयामि। भूरियवर गोत्रोत्पन्नस्य किशन महेश स्वामी नामधेयस्य दधिं समर्पयामि। कौंडिन्य गोत्रोत्पन्नस्य शुभा भंडारकर नामधेयस्य दधिं समर्पयामि। गर्ग गोत्रोत्पन्नस्य शिवी सुहाने नाम्निः दधिं समर्पयामि। काश्यप गोत्रोत्पन्नस्य पी संतोष कुमार नामधेयस्य दधिं समर्पयामि। नैन गोत्रोत्पन्नस्य गौरव चौधरी नामधेयस्य दधिं समर्पयामि। काश्यप गोत्रोत्पन्नस्य हेमन्तधरा नामधेयस्य दधिं समर्पयामि। गर्ग गोत्रोत्पन्नस्य योगेश शर्मा नामधेयस्य दधिं समर्पयामि। काश्यप गोत्रोत्पन्नस्य मदनलाल अरोरा नामधेयस्य दधिं समर्पयामि। वत्स गोत्रोत्पन्नस्य हरीशचंद्र मिश्रा नामधेयस्य दधिं समर्पयामि। वाशिष्ठ गोत्रोत्पन्नस्य माताजी नाम्निः दधिं समर्पयामि। अन्य गोत्रोत्पन्नस्य वत्स गोत्रोत्पन्नस्य प्राची मिश्रा नाम्निः मधुं समर्पयामि। गौतम गोत्रोत्पन्नस्य प्रीता सिंह नाम्निः मधुं समर्पयामि। तुच्छचय गोत्रोत्पन्नस्य प्रशांति पंडा नाम्निः मधुं समर्पयामि। वाशिष्ठ गोत्रोत्पन्नस्य सचिन सोमकुमार नामधेयस्य मधुं समर्पयामि। काश्यप गोत्रोत्पन्नस्य तुषार शर्मा नामधेयस्य मधुं समर्पयामि। आत्रेयस गोत्रोत्पन्नस्य तेजेश हर्षा मेलकोटे नामधेयस्य मधुं समर्पयामि। वाशिष्ठ गोत्रोत्पन्नस्य श्रीलक्ष्मी नाम्निः मधुं समर्पयामि। भारद्वाज गोत्रोत्पन्नस्य अभिषेक सिन्हा नामधेयस्य मधुं समर्पयामि। काश्यप गोत्रोत्पन्नस्य अपर्णा बजाज नाम्निः मधुं समर्पयामि। मित्तल गोत्रोत्पन्नस्य आंशु जैन नाम्निः मधुं समर्पयामि। भूरियवर गोत्रोत्पन्नस्य किशन महेश स्वामी नामधेयस्य मधुं समर्पयामि। कौंडिन्य गोत्रोत्पन्नस्य शुभा भंडारकर नामधेयस्य मधुं समर्पयामि। गर्ग गोत्रोत्पन्नस्य शिवी सुहाने नाम्निः। मधुं समर्पयामि। काश्यपगोत्रोत्पन्नस्य श्री संतोष कुमार नामधेयस्य मधुं समर्पयामि। नयन गोत्रोत्पन्नस्य गौरव चौधरी नामधेयस्य मधुं समर्पयामि। काश्यपगोत्रोत्पन्नस्य हेमन्तधरा नामधेयस्य मधुं समर्पयामि। गर्गगोत्रोत्पन्नस्य योगेश शर्मा नामधेयस्य मधुं समर्पयामि। शाण्डिल्यगोत्रोत्पन्नस्य प्रीतम शर्मा नामधेयस्य मधुं समर्पयामि। काश्यपगोत्रोत्पन्नस्य स्वस्तिक सिंह नामधेयस्य स्वस्तिका सिंह नाम्नीः मधुं समर्पयामि। काश्यपगोत्रस्य मदनलाल अरोरा नामधेयस्य मधुं समर्पयामि। वत्सगोत्रोत्पन्नस्य हरीशचंद्र मिश्रा नामधेयस्य मधुं समर्पयामि। वाशिष्ठगोत्रोत्पन्नस्य माताजी नाम्नीः मधुं समर्पयामि। सकुटुम्बानां सपरिवारस्य मधुस्नानं समर्पयामि। अन्यगोत्रोत्पन्नस्य वत्सगोत्रोत्पन्नस्य प्राची मिश्रा नाम्नीः घृतं समर्पयामि। गौतमगोत्रोत्पन्नस्य प्रीता सिंह नाम्नीः घृतं समर्पयामि। कृत्सचयगोत्रोत्पन्नस्य पार्थभारती भण्डानामधेयस्य घृतं समर्पयामि। वाशिष्ठगोत्रोत्पन्नस्य सचिन सोमकुमार नामधेयस्य घृतं समर्पयामि। काश्यपगोत्रस्य तुषार शर्मा नामधेयस्य घृतं समर्पयामि। आत्रेयसगोत्रस्य तेजेश हर्ष मेलकोटे नामधेयस्य घृतं समर्पयामि। भूर्यवरगोत्रोत्पन्नस्य किशन महेश स्वामी नामधेयस्य घृतं समर्पयामि। कौण्डिन्यगोत्रोत्पन्नस्य शुभा भण्डारकर नाम्नीः घृतं समर्पयामि। काश्यपगोत्रोत्पन्नस्य वी संतोष कुमार नामधेयस्य घृतं समर्पयामि। नयनगोत्रोत्पन्नस्य गौरव चौधरी नामधेयस्य घृतं समर्पयामि। काश्यपगोत्रोत्पन्नस्य हेमन्तधरा नामधेयस्य घृतं समर्पयामि। गर्गगोत्रोत्पन्नस्य योगेश शर्मा नामधेयस्य घृतं समर्पयामि। काश्यपगोत्रोत्पन्नस्य मदनलाल अरोरा नामधेयस्य घृतं समर्पयामि। वाशिष्ठगोत्रोत्पन्नस्य माताजी नाम्नीः घृतं समर्पयामि। सह कुटुम्बानां सपरिवारस्य घृतस्नानं समर्पयामि। अन्यगोत्रोत्पन्नस्य वत्रगोत्रोत्पन्नस्य प्राची मिश्रा नाम्नीः क्षीरं समर्पयामि। गौतमगोत्रोत्पन्नस्य प्रीता सिंह नाम्नीः क्षीरं समर्पयामि। कुत्सचयगोत्रोत्पन्नस्य पार्थसारथी पण्डानामधेयस्य क्षीरं समर्पयामि। वाशिष्ठगोत्रोत्पन्नस्य सचिन सोमकुमार नामधेयस्य क्षीरं समर्पयामि। काश्यपगोत्रोत्पन्नस्य तुषार शर्मा नामधेयस्य क्षीरं समर्पयामि। आत्रेयसगोत्रोत्पन्नस्य तेजेश हर्ष मेलकोटे नामधेयस्य क्षीरं समर्पयामि। वाशिष्ठगोत्रोत्पन्नस्य श्रीलक्ष्मी नाम्नीः क्षीरं समर्पयामि। शाण्डिल्यगोत्रोत्पन्नस्य शर्मिष्ठ पौल नाम्नीः क्षीराभिषेकं समर्पयामि। काश्यपगोत्रोत्पन्नस्य अपर्णा बजाज नाम्नीः क्षीरं समर्पयामि। कौशिकगोत्रोत्पन्नस्य सुविधा बालकृष्णा सोहानी नाम्नीः क्षीरं समर्पयामि। भूर्यवरगोत्रोत्पन्नस्य कृष्णमहेश्वामी नामधेयस्य क्षीरं समर्पयामि। कौण्डिन्यगोत्रोत्पन्नस्य शुभा भण्डारकर नाम्नीः क्षीरं समर्पयामि। गर्गगोत्रोत्पन्नस्य शिवि सुहाने नाम्नीः क्षीरं समर्पयामि। शिवगोत्रोत्पन्नस्य मीनाक्षी नाम्नीः क्षीरं समर्पयामि। काश्यपगोत्रोत्पन्नस्य वी संतोष कुमार नामधेयस्य क्षीरं समर्पयामि। नयनगोत्रोत्पन्नस्य गौरव चौधरी नामधेयस्य क्षीरं समर्पयामि। भारद्वाज गोत्रोत्पन्नस्य मधुर शर्मा नामधेयस्य क्षीरं समर्पयामि। भूरगोत्रोत्पन्नस्य अर्टिया मदर नाम्नीः क्षीरं समर्पयामि। काश्यपगोत्रस्य हेमन्तधरा नामधेयस्य क्षीरं समर्पयामि। गर्गगोत्रोत्पन्नस्य योगेश शर्मा नामधेयस्य क्षीरं समर्पयामि। शाण्डिल्यगोत्रोत्पन्नस्य प्रीतम शर्मा नामधेयस्य क्षीरं समर्पयामि। सबलगोत्रोत्पन्नस्य कुशाल महेश्वरी नाम्नीः क्षीरं समर्पयामि। काश्यपगोत्रोत्पन्नस्य आशीष पौल नामधेयस्य क्षीरं समर्पयामि। कौशिकगोत्रोत्पन्नस्य मनोज पांडे नामधेयस्य क्षीरं समर्पयामि। काश्यपगोत्रोत्पन्नस्य मदनलाल अरोरा नामधेयस्य क्षीरं समर्पयामि। नागसत्या नाम्नीः क्षीरं समर्पयामि। रचुरी श्वेता नाम्नीः क्षीरं समर्पयामि। विष्णुगोत्रोत्पन्नस्य अगस्त्य नामधेयस्य क्षीरं समर्पयामि। शिवगोत्रोत्पन्नस्य पृथ्वीराजन् नामधेयस्य क्षीरं समर्पयामि। भारद्वाजगोत्रस्य आदित्यनारायण सिंह नामधेयस्य क्षीरं समर्पयामि। वत्सगोत्रोत्पन्नस्य हरीशचन्द्रमिश्रा नामधेयस्य क्षीरं समर्पयामि। गोगडगोत्रोत्पन्नस्य वीरेन्द्रवर्मा नामधेयस्य क्षीरं समर्पयामि। वाशिष्ठगोत्रस्य माताजी नाम्नीः क्षीरं समर्पयामि। अन्नसन्द्रपल्यगोत्रोत्पन्नस्य अश्विनी भीनाम्नीः क्षीरं समर्पयामि। साल्या ऋषिगोत्रोत्पन्नस्य प्रतिभा सुरेश नाम्नीः क्षीरं समर्पयामि। सकुटुम्बानां सपरिवारस्य क्षीराभिषेकस्नानं समर्पयामि।